वर्तमानस्यां रमेशकरन्नामदेवस्यां ईश्वरी अस्यां सविता अस्या व्यवसिका अस्या विजयलक्ष्मीनामदेवस्यां पञ्चलिङ्गेश्वरीनामदेवस्यां सकुटुम्बानां नागराजन्नस्यां सुधा अस्यां वक्षनाश्री अस्यां धरण्या अस्यां तङ्गवेलवर्गल्नामदेवस्यां तमिलरसि अम्मालस्याम् आरो अमुदन् नामदेवस्यां सङ्गतगत एण्टर्प्रैसस् नामदेवस्यां कायनाम्बिकाभ्याय कनिष्ठकाभ्याय करतलकरपृष्ठाभ्योगां हृदयाय नमः। ग्रीं सरते शिखायैगं कवचाय होगत्नेत्रत्रयाय वशुः अस्त्राय पटो भूर्भुवस्वरोमिति दिग्भ्रन्दहम् ध्यानं समर्पयामि। ॐ ऋग्वेदाय स्वाहम्, ॐ यजुर्वेदाय स्वाहम्, ॐ सामवेदाय स्वाहा, अथर्वणवेदाय பாதி விநாயகருக்கு போட்டு नमः। வச்சிருக்கேன். விநாயகருக்கு வச்சது போக மீதி வச்சிருக்கேன். கலராக இருக்குதா? நல்லது தான். இல்லை, ஊற்றலாம்ல. ஆ. கலராக இருக்குதா? சந்தனம் போட்டு. इति।